अथ अथर्ववेदीया पृथिवी सूक्तम् ॐ सत्यं बृहद्रितामुक्रन्दीक्ष तपो ब्रह्मा यज्ञः पृथिवीन् धार यन्ती सा भूतस्य भव्यस्य पत्न्युरुल्लोकं पृथिवीना कृणोतु इदं पृथिव्याय इदं न मम ॐ असंवादन् बध्यतो मानवानाय यस्या उद्वतः प्रवतः समन्वहो नाना वीर्या औषधीर्याभिभर्ति पृथिवी नः प्रथान्नह आ, इदं पृथिव्याय इदं न मम ॐ यस्यां समुद्र उत सिन्धुराप यस्यामन्नङ्कृष्टयः संबभूवुः यस्यामिदं जिन्वति प्राणदीजत्सानो भूमिः पूर्वपेये ददात् स्वाहा इदं पृथिव्याय इदं न मम ॐ यस्याश्चतस्रः प्रदिशः पृथिव्याय यस्यामन्नङ्कृष्टयः सं बभूवुः याभिवर्ति बहुधा प्राणदीजत्सानो नो भूमिर्गोष्वप्यन्ने ददात स्वाहा इदं पृथिव्या इदं न मम ॐ यस्यां पूर्वे पूर्वजना विचक्रिरे यस्यां देवा असुरानाभ्यवर्तयन् गवामश्वानां वयसस्य विष्ठाभगम्भर्चः पृथिवीना ददात स्वाहा इदं पृथिव्याय इदं न मम ॐ विश्वम्भरा वसुधाणी प्रतिष्ठा हिरण्यवक्षा जगतो निवेशनी वैश्वानरम्भिप्रतीभुविरग्निन्द्रारृषभा द्रविणेनो ददातु स्वहा इदं पृथिव्याय इदं न ममः ॐ यां रक्षन्त्य स्वप्ना विश्वदानीं देवा भूमिं पृथिवीमप्रमादम् सानो मधुप्रियन्तु ह मधो उक्षतु वर्चसा स्वाहा इदं पृथिव्याय इदं न मम ॐ यार्णवेदी सलिलमग्र यस्याहृदयम् परमे व्योमं सत्येनावृत ममृतं पृथिव्याः स नो भूमिष्विशिन् बलम् राष्ट्रे स्वाहा इदं पृथिव्याय इदं न मस्या माचरास्समानी रहो रात्र अप्रमादं अप्रमादम् क्षरन्ति सा नो भूमिर्भूरिधारा वयो ओ दुहा मधोः उक्षतु वर्चस स्वाहा इदं पृथिव्याय इदं न मम ॐ यामश्विना वमि माताम् विष्णुर्यस्या विचक्रमे इन्द्रो याय चक्र आत्मनेन मित्रां शचीपतिः स नो माता पुत्राय मे पयः स्वाहा इदं पृथिव्याय इदं नमः ॐ गिरयस्ते पर्वता हिमवन्तो रन्यन्ते पृथिवी यो नमस्तु कृष्णाम् रोहिणीम् विश्वरूपान् ध्रुवाम् भूमिम् पृथिवीमिन्द्रगुप्ताम् अजितो हतो अक्षतो्यष्टाम् पृथिवीमहम् स्वाहा इदम् पृथिव्याय इदं न मम ॐ यत्ते मध्यम् पृथिवी यच्चभ्यञ्स्त ऊर्जस्त्वन्वस्तं बभूवुः तासु नो देह्यभि नः पवस्व माता भूमिः पुत्रोऽहम् पृथिव्याः पर्चन्यः पिता सा पिपर्तु स्वाहा इदम् पृथिव्याय इदं, इदं न वे यस्यां वेदिं परिगृह्णन्ति भूम्यां यस्याय यज्ञं तन्वते विश्वकर्मणः यस्यां मीयन्ते स्वरवः पृथिव्या मोब्धा शुक्र आहुत्याः पुरस्तात् स नो भूमिर्वर्धयत् वर्धमाना स्वाहा इदम् पृथिव्याय इदं न ममः ॐ यो न त्वेषः पृथिवीयः पृतः ज्ञात्यभीतासान्मनसा यो वधेन तन्नो भूमेरन्दया पूर्वकृत्वरि स्वाहा पृथिव्याय इदं न इदन्नमम ॐ त्वज्जातास्त्वयि चरन्ति बिभर्षि द्विपदस्त्वं चतुष्पदः देवे मे पृथिवी पञ्चमानवायेभ्य ज्योतिरमृतं मत्येभ्य सूर्यो रश्मिभिरा दनोति स्वाहा इदं पृथिव्याय इदं नममः ॐ तानः प्रजास्सन् दुह्रताम् समग्रावाचो मधु पृथिवी देहि मह्यं स्वाहा इदं पृथिव्याय इदं न ममः विश्वस्वं मातरमोषदीनान् ध्रुवां भूमिं पृथिवीन् धर्मना श्रिताम् शिवां स्योनामनुचरेम विश्वः स्वाहा इदं पृथिव्याय इदं न मम ॐ महत्सदस्तं महती बभूवित महान् वेगा ये चतुर्तुष्ठे वे महान् स्वेन्द्रो रक्षत्य सा न भूमे प्ररोचय हिरण्यस्येव सन्दृशी मान द्विक्षतश्चन स्वाहा इदं पृथिव्या इदं ममः अग्निर्भोग्यामौषधीष्वग्नि मापोभिप्रत्यग्निरश्मसु अग्निरन्तः पुरुषेषु गोष्वश्वेष्वग्नयः स्वाहा इदं पृथिव्या इदं न अग्निर्दिवा आतपत्यग्नेर्देवस्योर्वन्तरिक्षम् अग्निं मर्तास इन्दते हव्यवाहम् घृतप्रियं स्वाहा इदं पृथिव्याय इदं न ॐ पृथिव्यास्ति तज्ञास्विषी मन्तम् संशितम् मा कृणोतु स्वाहा इदम् पृथिव्याय ॐ भूम्याम् देवेभ्यो ददति यज्ञम् हव्यमरम् कृतम् भूम्या मनुष्यास्जीवन्ति स्वदयान्ने एनमत्याः सा नो भूमिः प्राणमायुर्ददात् जरदष्टिं मा पृथिवी कृणोतु स्वाहा इदं पृथिव्याय इदं न ममः ॐ यस्ते ए गन्धः पृथिवी सम्बभुव यं विप्रत्योषधयो यमापः यं गन्धर्वा अप्सरसश्च भेजिरे ते नमः सुरभिङ्कृणु मान द्विक्षतकश्चन स्वाहा इदं पृथिव्या इदं नमः ॐ यस्ते ये गन्धः पुष्करमाविवेशा यं सं जप्रसूर्याया विवाहे त्याः पृथिवी गन्धमग्रे ते नमः सुरभिं मान द्विक्षत स्वाहा इदं पृथिव्याय इदं ॐ यस्ते ए गन्धः पुरुषेषु श्रीषु पुंसु भगरुचिर्य अश्वेष् वीरेषु यो मृगेषुत हस्तिषु कन्यायां वज्रो यद्भूमे तेनस्मान् अपि संसृजमानो द्विक्षत कश्चन स्वाहा इदं पृथिव्या इदं नमः ॐ शिला भूमि रश्मापांशुसा भूमिः सन्धृतात् तस्यै हिरण्यवक्षसे पृथिव्या अकरं नमः स्वाहा इदम् पृथिव्याम ॐ यस्या वृक्षा वानस्पत्या ध्रुवास्तिष्ठन्ति विश्वः पृथिवीं विश्वधायसम् ृतामच्च वदामसि स्वाहा इदम् पृथिव्याय इदं, इदं न मुदीराना उदीराना नास्तिष्ठन्त प्रक्रामन्तः पद्भ्याम् दक्षिणा सव्याभ्याम् मा भूम्याम् स्वाहा इदम् पृथिव्याय इदं न ममः ॐ विमृग्वरीम् पृथिवीमा वदामि क्षमाम् भूमिम् ब्रह्मणा वावृथानाम् ऊच्यम् पुष्टम्भिप्रतिमन्नभागम् कृतम् त्वाभि निशी देवभूवे स्वाहा इदं पृथिव्याय इदं न ममः ॐ शुद्धाना आपस्तन्वे क्षरन्तु यो नस्ते दुरप्रिये तन्निदत्मः पवित्रे एन पृथिवीमो स्वाहा इदं पृथिव्याय इदं न मम ॐ यास्ते प्राची प्रदिश या उदे चीर्यास्ते भूमे अधराद्यास्त्यपस्याो नास्तान्यहं चरते भवन्तु मामनि निपप्तं भुवने शिश्रियानः स्वाहा इदम् पृथिव्याय इदं न मम ॐ मा नःपचान् पुरस्तान्न मोत्तरादाधरादुत स्वस्ति भो मेनो भव माविदन् परिपङ्क्तिनो बरी यो वदम् स्वाहा इदं पृथिव्याय इदं नम ॐ यावत्तेभि विपश्यामि भूमे सूर्ये एन मेदिना तावन्मे चक्षुर्मामेष्टोत्तरामुत्तरां समां स्वाहा इदं पृथिव्याय इदं न ममः ॐ यच्चया नः पर्यावर्ते दक्षिणं सव्यमभिभो मे पार्श्वम् उत्तानास्त्या प्रतीचीं रधिषे महे माहिंसीस्तत्र नो भूमे सर्वस्याप्रतिशिवरि स्वाहा इदं पृथिव्यायम् ॐ यत्ते भूमे विखनामि क्षिप्त्रम् तदपि रोहतु माते मर्मा विमृग्वरी माते हृदयमर्पिदं स्वाहा इदं पृथिव्याय इदं न ॐ ग्रीष्मस्ते ए भूमे वर्षाणि शरद्धे एमन्तः शिशिरो वसन्तः ऋतवस्ते हा। विहिता हायनी रहो रात्रे पृथिविनो दुहातां स्वाहा इदं पृथिव्याय इदं न ॐ याप सर्पं विजमाना विमृग्वरीयस्या सन्नग्नयो ये अप्स्यन्तः परादस्योन्दपी योनिन्द्रं वृणाना पृथिवीना वृत्रम् शक्राय दद्रे वृषभाय वृष्णे स्वाहा इदं पृथिव्याय इदं नमम ॐ यस्या आं यूपो यस्या आं ब्रह्मणो यस्या आं साम्ना यजुर्विदः युज्यन्ते यस्यामृत्विजः सोममिन्द्राय पातवे स्वाहा इदं पृथिव्याय इदं न मम ॐ यस्यां पूर्वे भूतकृता ऋषयोगा उदानृचुः सप्तसत्रेण वेधसो यज्ञेना तपसा स्वाहा इदं पृथिव्याय इदं नम ॐ सानो भूमिरादिशतु यद्दनं कामयामहे भग अनुप्रयुङ्क्तामिन्द्रयेतु पुरोगवस्वाहा स्वाहा इदं पृथिव्याय इदं नममः ॐ यस्यां गायन्ति नृत्यन्ति भूम्यां लभाः युध्यन्ते यस्या मा यस्यां वदति दुन्दुभिः सा नो भूमिप्रणुदतां सपत्ना सपत्नां मा पृथिवी स्वाहा इदं पृथिव्याय इदं नम ॐ यस्यामन्नं व्रीहियवो यस्यां यमाः पञ्चकृष्टयः भूम्याय पर्जन्यपत्न्यै नमोऽस्तु वर्षमे एतसे स्वाहा इदं पृथिव्याय इदं नमः ॐ यस्याः पुरो देवकृता क्षेत्रे यस्यां विकुर्वते प्रजापतिः पृथिवीं विश्वगर्भामाशा माषां माशाम् न कृणोत स्वाहा इदं पृथिव्या इदं न मम निधिं विप्रती बहुधा गुहा वसु मनिं हिरण्यं पृथिवी ददातु मे वसूनिनो वसुधारासमाना देवी ददातु सुमनस्य माना स्वाहा सु इदं पृथिव्या इदं न ॐ जनं विप्रती बहुधा विवाचसं नाना धर्माणं पृथिवी यथौकसं सहस्रं धाराद्रविनस्य मेदुहां तृवेवाधेनुरनपस्फुरन्ति स्वाहा इदं पृथिव्याय इदं न ॐ यस्ते सर्पो वृच्चिकस्तृष्टदन्ष्मा हेमन्ता जब्दो भ्रुमलो गुहाशये कृमिर्जिन्वत्पृथिवी यद्यदेजति प्रावृषि तन्नः सर्पन्म पस्तृपत्यशिवं तेन ननु मृड इदं पृथिव्या इदं न मम ॐ ये ते पन्था आनो बहवो जनाय न रथस्य वर्ण्यानासश्च यातवे याय सञ्चरन्त्युभये एभद्रपास्तं जये माना। मित्रमतस्करं यच्छिवं तेन न स्वाहा इदं पृथिव्याय इदं न मम ॐ मल्वम् विप्रति गुरुभृद्भद्रपापस्य वराहेन वराहेण विदान सोऽकराया विजिहीते मृगाय स्वाहा इदं पृथिव्याय इदं न मम ॐ येतारण्याः पशवो मृगावनि हिताः सिंहा व्याघ्राः पुरुषादश्चरन्ति उलम्बृकं पृथिवी दुच्चुनामित ऋक्षिकां रक्षो अपबाधयास्मत् स्वाहा इदं पृथिव्याय इदं न ये गन्धर्वा अप्सरसो ये चाराया किमि दिनः पिशाचान् सर्वा रक्षां तानस्मद्भूमे या वयः स्वाहा इदं पृथिव्याय इदं न मम ॐ यान् द्विपादः पक्षिणः सम्पतन्ति हंसाः वयांसि यस्यां वातो मातरिष्वेयत्ते रजांसि कृन्वंश्चा वयंश्च वृक्षान् वातस्य प्रवामुपवामनो वात्यर्चिः स्वाहा इदं पृथिव्याय इदं नमः ॐ यस्यां कृष्णमरुणं च संहिते अहोरात्रे विहिते भूम्यामधी वर्षेण भूमिः पृथिवी वृता सानो सा नो ददातु भद्र्या आ प्रिये धामनि धामनि स्वाहा इदं पृथिव्याय इदं न मम ॐ यौश्च मे इदं पृथिवी चान्तरिक्षं च मे व्यजः अग्निस्सूर्य आपो ॐ मेधां विश्वे देवास्य सन्ददुः स्वाहा इदं पृथिव्याय इदं नमः ॐ अहमस्मि सहमान उत्तरो नाम भूम्या अभीषाडस्मि विश्वाषाढ शामाशां विशासहि स्वाहा इदं पृथिव्याय इदं न मम ॐ अदो यद्देवि प्रथमान पुरस्ता देवैरुक्ताव्यसर्पमहित्वम् आत्वा आस्तु भूतमविषत्तदानीम् अकल्पा यथाः प्रदिशश्चतस्रः स्वाहा इदं पृथिव्याय इदं न मम ॐ ये ग्रामायदरण्यं याः सभा अधिभूम्या ये सङ्ग्रामास्समितयस्तेषु चारुवदे मते स्वाहा इदं पृथिव्याय इदं न ममः ॐ अश्वयिव रजो दुधुविताञ्जनान्या आक्षियन् पृथिवीं यादजायत भुवनस्य गोपा गोपावनस्पतीनां गृभिरोषधीनां स्वाहा ृथिव्याय इदं नमः ॐ यद्वदामि मधुमत् तद्वदामि यदीक्षे तद्वदन्ति मा द्विषी मानस्मि जातिमानवान्याह्तः स्वाहा इदम् पृथिव्याय इदं न ॐ शन्ति वा सुरभिस्यो न कीलालोग्नीपयस्वती भूमिरदी ब्रवीतु मे पृथिवीपयसा सह स्वाहा इदं पृथिव्याय इदं न मम ॐ यामन्त्यैजद्धविशा विश्वकर्मान्तरर्नवेरजसि प्रविष्टाम् भुजिष्यम् पात्रम् निहितम् गुहा यथा विर्भोगे अभवन् मातृमध्यः स्वाहा इदम् पृथिव्याय इदं नमः ॐ तमस्या वपनीजनानाम् अदितिकामधुध प्रप्रधाना यत्तवूनं तत्त आपूरयाति प्रजापतिः प्रथमजा ऋतस्य स्वाहा इदं पृथिव्याय इदं न मम ॐ उपस्तास्ते अनमीवा अयक्ष्मा अस्मभ्यं सन्तु पृथिवी प्रसूताः दीर्घन्न आयुः प्रतिबुध्यमान वयन्तुभ्यम् बलिहृतः स्यामः स्वाहा इदम् पृथिव्याय इदं न मम ॐ भूमे ए मा भद्रया सुप्रतिष्ठम् संविधानादिवा कवे स्त्रियां मा देहि भूत्या स्वाहा इदं पृथिव्याय इदं न मम इति अथर्ववेदीय पृथिवी सूक्तम्